ओम श्री गुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां तत्र स्तोपपदस्य व्यक्तिवाचित्वपक्षे तत्र अन्वयः कथं प्रतिपादनीयः इत्यंशः दृष्टः आसीत्। सम्प्रति इदानीं प्रथमार्थस्य भावनान्वये संसर्गः कः इति चिन्त्यते। प्रथमार्थस्य भावनान्वये संसर्गनिरूपणं। संसर्गश्च आख्यातनिपात उपात्त कर्तृत्वकर्मत्वमेव न तु कृदाद्युपात्तमपि। इदानीं प्रथमार्थस्य भावनान्वये आख्यातनिपात उपात्तकर्तृत्वं वा कर्मत्वं वा, आख्यातेनोपात्तकर्तृत्वं कर्मत्वं वा, निपातोपात्तकर्तृत्वं कर्मत्वं वा, कृदाद्युपात्तकर्तृत्वकर्मत्वादिकं तु स्वीकर्तुं न शक्यते। तेन पाठकश्चैत्रः पचति इत्यत्र चैत्ररूपप्रथमार्थस्य पाकक्रियाकर्तृत्वसंसर्गेणैव अन्वयः। किमर्थं कर्तृत्वसंसर्गेण अन्वयः न स्वीक्रियते? किमर्थम् इति प्रश्ने उच्यते। तत्र पाठकश्चैत्रः पचति इति वाक्यं। पाठकश्चैत्रः पचति इत्यस्मिन् स्थले पाठकः इत्यत्र पठधातोः नुल् प्रत्यये सति पाठकः इति अस्ति। तत्र कर्तृत्वाभिधानं वर्तते। कर्तृत्वाभिधानमस्ति। कृताद्युपात्तकर्तृत्वसंसर्गेण चैत्रस्य पाठक पदोपात्त तादृशनुलुपात्तकर्तृत्वसंसर्गेण यद्यन्वयः कृतो अन्वयः इत्येति स्वीक्रियते। इति स्वीक्रियते चेत् दोषः अग्रे उच्यते। इति न स्वीक्रियते, अपि तु आख्यातोपात्तकर्तृत्वसंसर्गेणैव। आख्यातं पचति इत्यत्र आख्यातमस्ति। तादृश आख्यातोपात्तं यत् कर्तृत्वं तत्संसर्गेण चैत्रस्य पचति इत्यत्र भावनायामेव अन्वयः, पाठकः इत्यत्र भावनायाम् अन्वयः न स्वीक्रियते इत्यर्थः। इत्यत्र चैत्ररूपप्रथमार्थस्य पाकक्रियाकर्तृत्वसंसर्गेणैव अन्वयः। पचति इत्यत्र तादृश अत्र आख्यातेन उपात्तं यत् कर्तृत्वं तादृशकर्तृत्वसंसर्गेणैव अन्वयः। तर्हि क्व अन्वयं प्राप्नोति, अन्वयः भवति इति चेत् पाकानुकूलकृतौ अन्वयः भवति इत्येवमस्ति स्थितिः। अत एव आख्यातोपात्तभावनायामेव योग्यत्वात्। अत एव यस्मात् आख्यात उपात्तकर्तृत्वसंसर्गेणैव अन्वयः, तस्मात् को अन्वयः? आख्यातोपात्तभावनायामेव अन्वयः। कृदुपात्तभावनायाम् अन्वयः वक्तुं न शक्यते। यतोहि आख्यातोपात्तकर्तृत्वसंसर्गेण कृदुपात्तकृतौ अन्वयः बाधितः भवति। तदेव उक्तम्, आख्यातोपात्तभावनायामेव अन्वयः। अत एव यस्मात् आख्यातोपात्तकर्तृत्वसंसर्गेण अन्वयः स्वीक्रियते, तस्मादेव आख्यातोपात्तभावनायामेव अन्वयः स्वीक्रियते योग्यत्वात्। न तु लिङ्ग अनन्वयित्वेपि कृदुपात्तायां पाठकृतौ तस्याम् आख्यातोपात्तकर्तृत्वसंसर्गेण योग्यत्वात्। यद्यपि लिङ्ग अनन्वयित्वं वर्तते, क्व इति चेत् पाठकः इत्यत्र कृत् प्रत्ययेन लक्षिताया कृतिः, तस्याः कृतेः लिङ्ग अनन्वयित्वं वर्तते। यतोहि तत्र लिङ्गसम्बन्धः नास्ति। सामान्यतः मीमांसकेन कथमुच्यते इति चेत् तस्यां भावनायां कारकाणाम् अन्वयः इति चेत् लिङ्ग अनन्वयि पदोपस्थाप्य भावनायां कारकाणाम् अन्वयः। अत्र कृदुपात्तभावनायाः लिङ्ग अनन्वयित्वं वर्तते चेदपि लिङ्ग योग नाम तथा भावना तु सामान्यतः योग्य एव अस्ति, परन्तु कर्तृत्वसंसर्गेण लिङ्ग अनन्वयित्वं बुद्धौ निधाय यदि युष्माभिश्चिन्त्यते तर्हि सा योग्य एव, अन्वयार्थं योग्य एव। तथापि तस्याम् आख्यातोपात्तकर्तृत्वसंसर्गेण अयोग्यत्वम् अस्ति इति कृत्वा तस्यां कर्तौ अन्वयः स्वीकर्तुं न शक्यते। किमर्थम् एवं वक्तव्यम्? आख्यातनिपात अन्यतरोपात्तकर्तृत्वकर्मत्वसंसर्गेण अन्वयः इति किमर्थं वक्तव्यं? कृदुपात्तकर्तृत्वसंसर्गेणाप्यन्वयः किमर्थं नेष्यते इति जिज्ञासायामुच्यते। एतादृशसंसर्गविशेष अनङ्गीकारे, विवक्ष अनङ्गीकारे वा विशेष अनङ्गीकारे एकः एव तथा भेदः नास्ति। एतादृशसंसर्गविशेष अनङ्गीकारे च चैत्रः पाठकेन पच्यते ओदनः इत्यस्याप्यापत्तेः इति यदि एवं न स्वीक्रियते, चैत्रः पाठकेन पच्यते ओदनः इति, तत्र चैत्रः पाठकेन पूर्वं
पाठकश्चैत्रः पचति इत्यत्र प्रथमान्त अर्थस्य चैत्रस्य प्रथमायाः अर्थभूतः यः चैत्रः तस्य पाठकः इत्यत्र कृतुपात्तकृतो अन्वयः कर्तृत्वसंसर्गेण यदि स्वीक्रियते अतः तादृशकर्तृत्व उपादानमस्ति इति कृत्वा चैत्रः इति प्रथमा इत्यदि निरूप्यते तर्हि तत्र पाठकेन ओदनः पच्यते इति वाक्यं पाठकेन ओदनः पच्यते कर्मणि प्रयोगः पच्यते ओदनस्य कर्मत्वं पाठकस्य अभिधानं नास्ति इति कृत्वा पच्यते इत्यत्र आख्यातेन पाठकस्य अभिधानं नास्ति कर्तृत्वस्य अभिधानं नास्ति इति कृत्वा पाठकस्य तत्र कर्मत्वमेव क्षन्तव्यः अनभिधानात् तृतीया एव भवति इत्येवम् अतः पाठकेन कर्तृकरणयोस्तृतीय इत्यनेन तृतीयविभक्तिर्भवति इति स्थितिः तत्र इदानीं चैत्रस्य पाठक कृतुपात्तकर्तृत्वसंसर्गेणाप्यन् यदि अन्वयः इष्यते तर्हि चैत्रः पाठकेन इत्यत्र कृतुपात्तकर्तृत्वसंसर्गेण चैत्रस्य पाठकृतो अन्वयः वक्तुं शक्यते तत्र च कर्तृत्वस्य अभिधानमस्ति इति कृत्वा चैत्रपदस्य अनन्तरं तत्र प्रथमविभक्तिः स्यात् अभिधाने प्रथमा भवति इति कृत्वा अतः चैत्रः पाठकेन पच्यते ओदनः इत्यस्याः व्यापत्तेः अतः आख्यातनिपात अन्यतरोपात्त एव कर्तृत्वं कर्मत्वम् अपेक्षते तत्र कृतुपात्तकर्तृत्वकर्मत्वादिसंसर्गेण अन्वयः वक्तुं न शक्यते अङ्गीक्रियते चेत् एतादृश प्रयोगः आपद्येत इत्येवम् अतः चैत्रः पाठकर्ता च द्वावपि पाककृतावेव तन्निरूपितकर्तृत्वसंसर्गेणान्वीयेते अतः किं वक्तव्यम् आख्यातोपात्तमित्येव वक्तव्यम् आख्यातनिपाताद्युपात्त अत्र तावत् चैत्रः पाठकः इत्युभयोः अपि पाठको नाम पाठकर्ता उभयोः अपि पाककृतावेव अन्वयः आख्यातोपात्तकर्तृत्वसंसर्गेण अन्वयश्चेत् पच्यते इत्यत्र पाकानुकूलकृतावेव अन्वयः वक्तव्यः अतः पाककृतावेव तन्निरूपितकर्तृत्वसंसर्गेण अन्वयः वक्तव्यः भवति उभयोः अपि तयोः परस्परम् अभेदभानं तु पूर्ववत् चैत्रः पाठकः अनयोः यः अभेदः भासते चैत्रेण पाठकेन पच्यते ओदनः इति एवं भवति इदानीं यतो हि आख्यातोपात्तकर्तृत्वसंसर्गेण अन्वयः इति वक्तव्यम् आख्यातोपात्त अत्र तावत् आख्यातेन कर्तृत्वं न नाम अत्र आख्यातोपात्तं नाम आख्यातेन अभिधानं योग्यम् अभिधातुं योग्यं यत् कर्तृत्वम् इत्येवम् अभिप्रायः अस्ति अत्र यद्यपि आख्यातेन कर्तृत्वं नाभिहितम् इति कृत्वा तादृशसंसर्गेण अत्र अभिधाना तृतीया तत्र भवति इत्येवम् कर्मत्वं तत्र अतः आख्यातेन कर्तृत्व अभिधानम् अत्र न भवति कर्मणि प्रयोगे कथञ्चिदपि कर्तृत्व अभिधानयोग्यत्वमपि नास्ति तादृशकर्तृत्वसंसर्गेण चैत्रस्य अन्वयः वक्तुं न शक्यते मया शक्यते इत्युक्तं न शक्यते अतः चैत्रेण कर्तृत्वस्य प्रथमार्थः तत्र कर्तृत्वसंसर्गेण अन्वयः वक्तुं न शक्यते यतोहि आख्यातो न कर्तृत्वं नाभिहितम् इति कृत्वा तेन संसर्गेण अन्वयः वक्तुं न शक्यते अनभिधानात् तत् तृतीया भवति चेत् पुनः तृतीयार्थः कर्तृत्वम् अतः विभक्त्युपात्तकर्तृत्वं द्वारीकृत्य अन्वयः इत्येवं तावत् तत्र निरूप्यते इति अस्ति स्थितिः इदानीं चैत्रेण पाठकेन इत्यत्र अभेदभानं भवति तत् कथम् इति चेत् पूर्वं नाम मानसबोधविषयत्वमादाय अथवा अभेदः अभेदस्य संसर्गकुक्षौ प्रवेशं स्वीकृत्य यथा नीलोघटः इत्यादिषु स्थलेषु यथा उक्तं तद्वदत्रापि चिन्तयितुं शक्यते इत्येवं चैत्रस्य पाठकृत्याश्रयत्वभानं तु सर्वमते मानसमेव कस्यापि मते अत्र व्याकरणानुरोधेन वा भवतु नैयायिकमतानुरोधेन वा भवतु पाठकृत्याश्रयत्वभानं तु तत्र मानसबोधविषयः इत्येव वक्तव्यम् तत्र शब्दमर्यादया तु तथा लम्बयितुं न शक्यते इति अतः चैत्रस्य पाठकृत्याश्रयत्वभानं सर्वमते मानसमेव कथञ्चिदपि तत्र योग्यत्वम् उपपादयितुं शाब्द मर्यादया उपपादनं कर्तुं कस्यापि मते न शक्यते इत्येवम् इति मूले अंशः दृष्टः व्याख्यानं नीलो घटोऽस्ति इत्यादौ एकस्याः एव भावनायाः सत्त्वात् तस्यामेव प्रथमाद्वयार्थस्य पृथगन्वयेऽपि भावनाद्वयसत्त्वे कुत्र अन्वयः इत्यपेक्षायां प्रथमार्थस्य आख्यातनिपातोपात्तभावनायामेव अन्वयः न कृत्प्रत्ययोपात्तभावनायामपि इत्यः संसर्गश्चेति
अत्र नीलो घटः अस्ति, नीलः घटः अस्ति इत्यादिषु स्थलेषु अस्तिपदोपात्त नाम अस्तिस्थले अस्ति इत्येवं तिङ् अस्ति, तादृशतिङ् उपात्ता भावना एका एव वर्तते इत्येवं सामान्यतः एकमेव आख्यातमस्ति, कृदादिकं किमपि तत्र नास्ति। इति अतः भावना बोधकशब्दः एकः एव वर्तते इति अन्ततो गत्वा। अतः एकस्याः एव भावनायाः सत्त्वात्, एकस्य एव भावनाया नाम तथा वाचकशब्दः एकः एव अस्ति इति कृत्वा एका एव भावना बुध्यते। अतः तस्यामेव प्रथमाद्वयार्थस्य पृथगन्वयः पूर्वं निरूपितः, नीलः घटः अस्ति इत्यादिषु स्थलेषु। यत्र भावनाद्वयं भवति, नाम भावनाबोधकपदद्वयं भवति, भावनाबोधकपदद्वयवशात् भावनाद्वयं प्रतीयते, तत्र कस्यां भावनायाम् अन्वयः इत्येवम् अपेक्षा भवति इति। अतः प्रथमार्थस्य उपात्तभावनायामेव अन्वयः इत्येवम् अंशः वक्तव्यः। कृदुपात्तभावनायाम् अन्वयो न भवति इत्यपि वक्तव्यमस्ति। अतः किं संसर्गस्य इत्यादि विचारः आरब्धः इति। प्रथमार्थस्य आख्यातार्थभावनानाश्च सम्बन्धः इत्यर्थः। संसर्गः तयोर्मध्ये संसर्गः इति चेत् प्रथमार्थः आख्यातार्थभावना अनयोर्मध्ये सम्बन्धः कः इति चेत् आख्यातनिपातोपात्तकर्तृत्वक्रमत्वादिकमेव। आख्यातनिपाते इति अन्यतरोपात्ते इत्यर्थः। कृदादीत्यादिपदेन तद्धितस्य ग्रहणं न कृदाद्युपात्तभावनायाम् इति तत्र आदिशब्देन तद्धित तत्र कृतपूर्वी इत्यादिषु स्थलेषु अपि कृतेर्बोधः इष्यते, तस्य वारणम्। तेन निरुक्तार्थस्वीकारेण तेन पाठकश्चैत्रः पचति इत्यत्र तेन निरुक्तार्थस्वीकारेण प्रथमतः विशेष्यस्य अन्वयप्रकारमाह चैत्ररूपेति, चैत्ररूपस्य प्रथमार्थस्य इत्यर्थः। पाकक्रियाकर्तृत्वसंसर्गेणान्वयः इत्येवं विशेष्यस्य अन्वयप्रकारं चैत्रस्य अन्वयः उच्यते प्रथमार्थस्य। अत एव आख्यातनिपात अन्यतरोपात्तकर्तृत्वकर्मत्व एव संसर्गः इति स्वीकारादेव। अत एव आख्यातोपात्तभावनायामेव। अत एव नाम कः अर्थः इति चेत् यस्मात् आख्यातनिपात अन्यतरोपात्तकर्तृत्वकर्मत्व अन्यतरसंसर्गेणैव अन्वयः इति यस्मात् नियमः तस्मात् भावनायामेव इत्येवम् उक्तम्। अन्वयः इति तत्र अध्याहारः कर्तव्यः योग्यत्वात्, तस्य तद्भावनाश्रयत्वात्। चैत्रस्य तादृशभावनाश्रयत्वेन योग्यत्वमस्ति इति कृत्वा तथा स्वीकर्तुं शक्यते इति। एव शब्दव्यावर्त्यमाह नत्विति, न तु लिङ्ग अनन्वयित्वेपि तत्र पाकक्रियाकर्तृत्वसंसर्गेणैव अन्वयः इत्येवम् उक्तं। एवकारेण किञ्चित् व्यावर्त्यते, किं तत् इति चेत् न तु लिङ्गानन्वयित्वेपि इत्यादि। कृदुपात्तायामिति कृत्प्रत्ययेन लक्ष्याणाम्। कृदुपात्तभावना कृत्प्रत्ययस्य कर्तरि यदि शक्तिर्वर्तते तर्हि कथं कृतिर्बुध्यते इति चेत् लक्ष्यते इति। अतः कृत्प्रत्ययेन लक्ष्याया भावना तस्यां भावनानां तस्यां कृदर्थभावनानाम् इत्यर्थः। अयोग्यत्वात् पाककर्तृत्ववद्भावना आश्रये पाठकृतेरभावात् नष्टत्वात् इति भावः। इदानीं आख्यातोपात्तकर्तृत्वसंसर्गेणैव अन्वयः इति नियमः उक्तः। तथा च अत्र पाककर्तृत्ववद् भावना वर्तते। कर्तृत्ववद्भावना नाम कर्तृत्वनिरूपिका भावना, तदाश्रयीभूते पुरुषे पाठकृतिः वक्तुं न शक्यते। यतोहि यदा पाकानुकूलकृतिरस्ति तत्र पाठानुकूलकृतिर्नास्ति इत्येवम् अभिप्रायः अस्ति। नष्टत्वात् इति भावः। वस्तुतः भवतु तत्र नष्टत्वम् इत्यादिकम् अपि वक्तुं शक्यते, परन्तु युगपत् क्रियते इत्यपि पाठकाले पाकोऽपि क्रियते, पाकः करणकाले पाठः अपि क्रियते, वेदपाठादिकं तथा कर्तुं शक्यते इत्यादि चिन्त्यते चेत् यत् पूर्वं निरूपितम् आख्यातोपात्तकर्तृत्वसंसर्गेण अन्वयः, पाठक इत्यत्र कृदुपात्तकृतौ आख्यातोपात्तकर्तृत्वसंसर्गेण अन्वयः बाधितः इत्येवं रूपेण अत्र विचारः कर्तुं शक्यते इति। एतादृशसंसर्गविशेष अनङ्गीकारे एतादृशे इति आख्याताद्युपात्तकर्तृत्वमेव न कृताद्युपात्तमपि इति तम् अपि इति यः संसर्गविशेषः उक्तः तादृशसंसर्गविशेषः यदि न स्वीक्रियते इत्येवम्। अयं यः आख्याताद्युपात्तकर्तृत्वमेव संसर्गः
कृदाद्युपात्तकर्तृत्वं न संसर्गः इति नियमः यस्मात् स्वीकृतः तादृशविशेष अङ्गीकारः यदि न स्वीक्रियते, संसर्गविशेषः एवं रूपेण यदि न निरूप्यते इत्येवम् अनङ्गीकारे चैत्रः पाठकेनेति कर्मणि लकारे कर्तृत्वस्य अनभिधानात् उभयत्रापि तृतीयायां चैत्रेण पाठकेन पच्यते तण्डुलः इति प्रयोगः उपपद्यते। चैत्रस्य कृतुपात्तभावनायाम् अन्वये तु कृता कर्तृत्वस्य अभिहितत्वात् प्रथमापत्तिः इति भावः। इति तर्हि कर्मणि लकारे पच्यते तण्डुलः इत्येवम् अस्ति। पच्यते तण्डुलः इति वर्तते। तस्मात् कर्मणि लकारः वर्तते। कर्मणि लकारे कर्तृत्वस्य अभ्युधानमेव न भवति वस्तुतः इति कृत्वा उभयत्रापि तृतीया युज्यते। चैत्रेण पाठकेन इत्यत्र उभयत्रापि तृतीया युज्यते। अतः अयं प्रयोगः उपपादयितुं शक्यते। चैत्रस्य कृतुपात्तभावनायाम् अन्वये तु यदि आख्यातोपात्तकर्तृत्वमेव संसर्गः इत्युक्तं कृतुपात्तकर्तृत्वसंसर्गेणाप्यद्यन्वयः इष्यते। कृतुपात्तभावनायाम् अन्वयः यदि स्वीक्रियते कृतकर्तृत्वस्य अभिधानं वर्तते इति कृत्वा यतोहि कृत् प्रत्ययेन नुल् प्रत्ययेन कर्तृत्वस्य अभिधानं वर्तते। अतः तत्र प्रथमा विभक्तिः स्यात्। चैत्रः पाठकेन इति एवं स्यात् इत्येवं भावः। अतः अतश्चैत्रः पाठकर्ता च द्वावपि इत्यस्ति। अतः नाम अस्मात् दोषात् यस्मात् चैत्रेण पाठकेन इति वक्तव्ये चैत्रः पाठकेन इति प्रयोगस्य तादृशदोषः वर्तते इति कृत्वा उभयोरपि चैत्रस्य पाठकर्तुश्च उभयोरपि तन्निरूपितकर्तृत्वसंसर्गेण अन्वयः इति यदुक्तं तद् तन्निरूपिते इति कर्त्राख्याते आख्यातार्थकृतिनिरूपिते इत्यर्थः अन्वीयेते इति अनुपूर्वकात् ईङ्गताविति दैवादिकात् धातोः कर्तरिनटि प्रथमपुरुषद्विवचने इदं रूपम्। अनु उपसर्गपूर्वक ईङ्गतौ इति धातुः तस्मात् धातुः नाम दिवादिगणे पठितः धातुः कर्तरि लट्लकारः तत्र प्रथमपुरुषे द्विवचनं अन्वीयेते इत्येवं रूपं भवति। चैत्रः पचति पाठकः पचति इति पृथगेव अन्वयः इति भावः अन्ततो गत्वा तयोः चैत्रपाठकयोः तयोः परस्परम् अभेदभानन्तु इति तयोर्नाम चैत्रपाठकयोः परस्परेति चैत्रः पाठकाभिन्नः पाठकश्चैत्राभिन्नः इत्यभेदेन भानं मानसमेव भवति। पूर्ववत् मानसं शाब्दं वा इत्येव। ननु धर्मिणोः अभेदभानेऽपि चैत्रे पाठकृत्याश्रयत्वभानस्य अनुपपत्तिः अत आह चैत्रस्य पाठेति। यद्यपि धर्मिणोः अभेदभानं भवता उक्तं मानसबोधविषयत्वमादाय अभेदभानं चैत्रस्य पाठकस्य अभेदभात् परन्तु चैत्रे पाठकृत्याश्रयत्वभानं वक्तव्यं तद् उपपादितं न भवति किल इति पाठकृत्याश्रयत्वभानस्य अनुपपत्तिः अतः चैत्रस्य पाठेति सर्वमते नामार्थयोः अभेदेनान्वयः इति वादिनाम् अपि मते नामार्थयोः अभेदेनान्वयः इति स्वीक्रियते चेत् अत्र इदानीं पुनः कृत्याश्रयत्वं चैत्रे वक्तुं न शक्यते साक्षात् अभेदेन भानं वर्तते इति कृत्वा अभेदेन नामार्थयोरभेदेनैव भानं वक्तव्यं। तस्मात् पाठकश्चैत्रः इत्यत्र कृत्याश्रयत्वं पाठकृत्याश्रयत्वं चैत्रे तत् मानसमित्येव वक्तव्यं भवति अन्यागतिर्नास्ति। तत्र धर्मिणोरेव प्राथमिकबोधे अभेदेनान्वयः कृत्याश्रयत्वबोधस्तु न शब्दतः लभ्यते इति भावः। तेषां मते धर्मिणोरेव प्राथमिकबोधे अभेदेनान्वयः अस्मन्मतेन नैयायिकमते धर्मिणोरेव चैत्रपाठकयोः अभेदसम्बन्धेन अन्वयः प्राथमिकबोधे स्वीक्रियते चेदपि कृत्याश्रयत्वबोधस्तु शब्दतः न लभ्यते अतः मानसबोधविषयत्वमेव अङ्गीकार्यम् इत्येवम् इति अत्र व्याख्यानं दृष्टम्। इदानीं पुनः कर्मलकारस्थले संसर्गः संसर्गे निपातग्रहणस्य सार्थक्यमित्यंशद्वयं निरूप्यते। कर्तृलकारस्थले एतावता दृष्टः अन्वयः आख्यातोपात्तकर्तृत्वसंसर्गेणान्वयः इत्यत्र निरूपणं दृष्टम्। इदानीम् आख्यातोपात्तकर्मत्वसंसर्गेणान्वयः इत्यत्र विवरणं क्रियते। एवञ्च तत्र निपातग्रहणस्यापि आख्यातनिपातोपात्तम् इत्यत्र निपातशब्दः किमर्थं स्थापितः इत्यपि विचारः क्रियते। आदौ कर्मलकारस्थले विचारः एवं पक्वः ओदनः भुज्यते इत्यत्रापि ओदनरूपप्रथमार्थस्य
भोजनकृतिनिरूपितकर्मत्वसंसर्गेण भोजनकृतावेव अन्वयः न तु पाककृतिकर्मत्वेन पाककृतौ कृतुपात्तायाम्। पक्वः ओदनः भुज्यते इत्येवं कर्मणि लकारः वर्तते, भुज्यते इति कर्मणि प्रयोगः वर्तते। तत्र पक्वः ओदनः भुज्यते इति प्रयोगः साधुः वर्तते। तत्र ओदनस्य अन्वयः वक्तव्यः। ओदनपदादनन्तरं या प्रथमा अस्ति तस्याः प्रथमायाः ओदनः इत्येव अर्थः। तस्य प्रथमार्थस्य अन्वयः अत्र निरूपणीयः। पूर्वं यद् निरूपितम् आख्यातोपात्तकर्मत्वसंसर्गेण अन्वयः। कर्मणि प्रयोगे आख्यातोपात्तकर्मत्वसंसर्गेण अन्वयः। यदि आख्यातोपात्तं कर्मत्वम् इत्यत्र भुज्यते इत्यत्र आख्यातमस्ति तदुपात्तकर्मत्वं तादृशसम्बन्धेन अन्वयश्चेत् ओदन भोजनानुकूलकृतौ एव तस्य ओदनस्य अन्वयः वक्तव्यः इति। अतः ओदनरूपप्रथमार्थस्य भोजनकृतिनिरूपितकर्मत्वसंसर्गेण भोजनकृतावेव अन्वयः। अत्र पक्वः इत्यत्रापि कृत् तत्र क्तप्रत्ययः वर्तते। क्तप्रत्ययानुरोधेन क्तप्रत्ययेन तत्र कृतिर्लक्ष्यते। तस्यां कृतौ ओदनस्य अन्वयः भवतु। यतोहि ओदनः कर्मत्वसंसर्गेण अत्राप्यन्वयितुं प्रभवति। अत्रापि कर्मत्वस्य अभिधानं वर्तते। पक्वः इत्यत्र कर्मणि प्रत्ययः वर्तते इति कृत्वा कर्मणि प्रत्ययेन कर्मत्वस्य अभिधानं वर्तते। एवञ्च कृतेः लक्षणापि वर्तते, कृतौ लक्षणापि वर्तते इति कृत्वा क्तप्रत्ययोपात्तकर्मत्वसंसर्गेण क्तप्रत्ययोपात्तकृतौ अन्वयः भवतु इति चेत् न तु पाककृतिकर्मत्वेन पाककृतौ कृतुपात्तायां। किमर्थं तथात्वे ओदनः पक्वं चैत्रो भुङ्क्ते इत्यस्याप्यापत्तेः। यदि अत्र कृतुपात्त कर्तृत्वसंसर्गेण अन्वयः स्वीक्रियते तथात्वे कृतुपात्त कर्मत्वसंसर्गेण अन्वयः यदि प्रथमार्थस्य स्वीक्रियते चेत् ओदनः पक्वं चैत्रो भुङ्क्ते इत्यस्याप्यापत्तेः। अत्र कर्तरिप्रयोगः भुङ्क्ते इति कर्तरिप्रयोगः। पक्वं चैत्रः पक्वं भुङ्क्ते इत्यत्र समीचीनतया वर्तते। कर्तृत्वोपादानमस्ति इति कृत्वा चैत्रपदादनन्तरं प्रथमा। पक्वम् इत्यत्र तत्र कर्मणः अभिधानं नास्ति इति कृत्वा पक्वम् इत्यत्र द्वितीया इति सामान्यतः युज्यते। इदानीं तावत् तत्र ओदनस्य पाककृतौ यद्यन्वयः इष्यते कृतुपात्तकर्मत्वसंसर्गेण यद्यन्वयः पाककृतौ इष्यते तर्हि तत्र पक्वम् इत्यत्र कर्मत्वस्य अभिधानं वर्तते इति कृत्वा कृतुपात्तकर्मत्वस्य अभिधानात् तदीयकृतौ अन्वये स्वीक्रियमाणे ओदनः इति प्रथमा आपद्येत इत्येवम्। अतः ओदनः पक्वं चैत्रो भुङ्क्ते इत्यस्याप्यापत्तेः। अतस्तत्रापि पूर्ववदेव अन्वयः वक्तव्यः। पूर्ववदेव नाम आख्यातोपात्त कर्मत्वसंसर्गेणैव कर्तृत्वसंसर्गेणैव अन्वयः इति वक्तव्यम्। तथा सति आख्यातोपात्त कर्मत्वमिति वक्तुं न शक्यते। यतोहि कर्तरि आख्यातमस्ति। अतः कर्तृत्वस्य अभिधानं वर्तते चेदपि कर्मत्वाभिधानं नास्ति इति कृत्वा आख्यातोपात्तकर्मत्वसंसर्गेण अन्वयः इति न भवति इति कृत्वा अयम् अंशः बाधितः अस्ति इति कृत्वा पुनः द्वितीया तत्र वक्तव्या भवति। ओदनं पक्वं चैत्रो भुङ्क्ते इत्येव तत्र वक्तव्यं भवति इति। एतावता कर्मलकारस्थले संसर्गः निरूपितः। इदानीं तत्र निपातग्रहणस्य सार्थक्यमुच्यते। चैत्रः इव मैत्रो गायति विषवृक्षोऽपि संवर्ध्य स्वयञ्छेत्तुमसाम्प्रतम् इत्यत्र आख्यातोपात्तकर्तृत्वकर्मत्वाभावेऽपि इवादि निपातोपात्तकर्तृत्वकर्मत्वसंसर्गेण तदुपात्तभावनायां लिङ्ग अन्वयरहितायां चैत्रविषवृक्षयोः प्रथमोपात्तयोः अन्वयाच्च निपातेति। अस्य सार्थक्यमुच्यते। निपातग्रहणस्य सार्थक्यं चैत्रः इव मैत्रो गायति इति वर्तते। तत्र चैत्रः इव मैत्रो गायति इत्यस्मिन् स्थले गायनकर्तृत्वम् इव शब्दस्य अर्थः गायनकर्तृत्वसादृश्यम् इव शब्दस्य अर्थः तत्र कर्तृत्व उपादानं वर्तते। अतः चैत्रस्य इव शब्द उपात्त कृतौ अन्वयः वर्तते। तत्र कर्तृत्वस्य अभिधानमस्ति इति कृत्वा प्रथमा तत्र युज्यते इति वक्तव्यम्। अत्र आख्यातोपात्तकर्तृत्वसंसर्गेण उच्यते चैत्रः प्रकृतेन न गायति अपि तु मैत्रः गायति। अतः गानकर्तृत्वं चैत्रस्य नास्ति। यादृश आख्यातोपात्तकर्तृत्वं तु चैत्रस्य नास्ति इति कृत्वा चैत्रस्य प्रथमा न स्यात्। यदि आख्यातोपात्तकर्तृत्वसंसर्गः इत्येव स्वीक्रियते
चैत्रस्य प्रथमा न स्यात् इत्यापत्तिः अस्ति। अतः तत्र निपाति इति दत्तम्। इदानीं निपात इव इति निपातमस्ति। तादृशनिपातेन उपात्तं यत् कर्तृत्वं तत् संसर्गेण चैत्रस्य इव शब्दबुद्धायां कृतौ लिङ्गान्वयरहितायाम् अन्वयः उच्यते इति कृत्वा अनुपपत्तिर्नास्ति एवम्। अनन्तरं कर्मस्थले उदाहरणमुच्यते विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इत्यत्र आख्यातोपात्तकर्तृत्व इत्यत्रापि तथा। अत्र असाम्प्रतम् इति निपातेन कर्मणः अभिधानं वर्तते, न युज्यते इत्यस्मिन् अर्थे असाम्प्रतमिति भवति। अतः कर्मणः अभिधानमस्ति, अभिधानं वर्तते, निपातेन कर्मणः अभिधानमस्ति इति कृत्वा विषवृक्षोऽपि इत्यत्र प्रथमा निपातोपात्तकर्मत्वसंसर्गेण असाम्प्रतमित्यत्र अन्वेति इति अतः तत्रापि कृतो अन्वेति इति कृत्वा तत्रापि अनुपपत्तिर्नास्ति, प्रथम उपपादयितुं शक्यते इत्येवम्। यदि तु तत्र आख्यातोपात्तकर्तृत्वसंसर्गेणैव अन्वयः इति चेत् अत्र तथा किञ्चित् आख्यातं नास्ति इति कृत्वा तत्र पुनः अनुपपत्तिः स्यात्। अन्यथा अस्ति इत्यादि किञ्चित् अध्याहारः विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतं भवति इत्यादि किञ्चित् अध्याहर्तव्यं स्यात्। तत्र कर्तरिप्रयोगः वर्तते। आख्यातोपात्तकर्तृत्व सम्बन्धः विषवृक्षस्य बाधितः वर्तते इति कृत्वा पुनः अत्र द्वितीयादिकं स्यादित्याद्यापत्तिः। अतः इत्यत्र आख्यातोपात्तकर्तृत्वकर्मत्वाभावेऽपि इवादिनिपातोपात्त आदिशब्देन इव असाम्प्रतमिति निपातोपात्तकर्तृत्वकर्मत्वसंसर्गेण तदुपात्तभावनायां लिङ्गान्वयरहितायाम् उभयत्रापि इव शब्देन उपात्ता भावना लिङ्गान्वयरहिता, असाम्प्रतमिति निपातोपात्ता भावनापि लिङ्गान्वयरहिता। अतः तस्यां भावनायां चैत्रस्य विषवृक्षस्य च इव इत्यत्र चैत्रस्य इव इति नाम इवार्थे चैत्रस्य असाम्प्रतमित्यर्थे विषवृक्षस्य च प्रथमोत्पात्तयोः अर्थयोः अन्वयः वर्तते इति कृत्वा तत्सङ्ग्रहार्थं निपात इति ग्रहणं कृतम्। तदेवं पाणिनिमते प्रथमार्थनिष्कर्षः निरूपितः अस्ति इति अयमंशः दृष्टः। अत्र इदानीं व्याख्यानं कर्मलकारस्थले संसर्गमाः एवं पक्वः ओदनः इति। कर्माख्यातेन कर्मत्वस्य लक्षणया अभिधानात् द्वितीया न प्रवर्तते। अत्र पक्वः ओदनः भुज्यते इत्यत्र कर्मणः अभिधानमस्ति, कर्मत्वस्य अभिधानमस्ति इति कृत्वा द्वितीयायाः प्रवर्तनं नास्ति। कर्माख्यातेन कृतेरभिधानात् तत्रैव प्रथमार्थस्य अन्वयः। कर्माख्यातस्थलेऽपि कृतिर्बुध्यते इति मीमांसा। भुज्यते इत्यत्र भोजनकरणिका कृतिर्बुध्यते, तस्यां कृतो ओदनस्य कर्मत्वेन अन्वयः। तदाह भोजनकृति इति। कृतुपात्तायां कर्मकृत् प्रत्ययलक्ष्यायां कृतुपात्तायां कर्मकृत् नाम तत्र कृतप्रत्ययादयः कर्मणि कृत् प्रत्ययाः भवन्ति। अतः कर्मणि ये कृत् प्रत्ययाः ते कर्मकृत् प्रत्ययाः, तल्लक्ष्यायां कृतो अन्वयः न भवति इति। तथात्वे कृतुपात्तायाम् अन्वये स्वीक्रियमाणे कृतुपात्तायाम् अपि भावनायां यद्यन्वयः स्वीक्रियते चेत् ओदनः पक्वम् इत्याद्यापत्तिः। कर्त्राख्याते कर्मत्वस्य अनभिधानात् उभयत्र द्वितीया युज्यते। ओदनस्य यदि कृतुपात्तायामपि भावनायाम् अन्वये स्वीक्रियमाणे तेन कर्मत्वस्य अभिधानात् ओदने प्रथमापत्तिः इति भावः अयमंशः सम्प्रति दृष्टः। पूर्ववदेव कर्त्राख्यातवदेव पृथगेव भावनायाम् अन्वयः। पूर्वं यथा निरूपितं कर्तृस्थले तद्वदत्रापि भावनायामेव अन्वयः वक्तव्यः। तथा सति तत्र आख्यातोपात्तकर्तृत्वं नास्ति इति कृत्वा आख्यातोपात्तकर्तृत्वमस्ति, कर्मत्वं नास्ति इति कृत्वा ओदनशब्दस्य अनन्तरं द्वितीयविभक्तिर्भवति इति सर्वम् उपपादयितुं शक्यते। संसर्गशरीरे निपातग्रहणस्य प्रयोजनमाह चैत्र इवेति। चैत्रैव मैत्रो गायति इत्यादिषु स्थलेषु कर्मत्वसम्बन्धित्वेनाह विषवृक्षोऽपि इति। प्रथमतः कर्तृत्वम् अभिप्रेत्य द्वितीयं कर्मत्वम् अभिप्रेत्य आख्यातोपात्ते इति। आद्ये गानभावनाकर्तृत्वं चैत्रे नास्ति, द्वितीये आख्याताभावेन कर्मत्वाभावः इति भावः। आद्ये गानभावनाकर्तृत्वं चैत्रे नास्ति इति। तत्र चैत्रः इव मैत्रो गायति इत्यत्र गानकर्तृत्वं चैत्रस्य नास्ति, आख्यातोपात्तकर्तृत्वं चैत्रस्य नास्ति। द्वितीये आख्यातमेव नास्ति इति कृत्वा तत्कर्मत्वं वक्तुमेव न शक्यते इति भावः। अतस्तत्र अन्वयोपपत्तये निपातग्रहणम् आवश्यकमिति भावः। ननु तथापि कथं तदन्वयः? अत आह इवादीति।
तत्र तर्हि को अन्वयः कृतिः को अस्ति इत्यादि प्रश्नस्य अतः उक्तम् इवादिनिपातोपात्तकर्तृत्व तदुपात्तायां भावनायाम् इत्याद्युक्तम् आदिना साम्प्रतम् इति निपातस्य ग्रहणं कर्तृत्वे इति आद्ये इवशब्देन गानकर्तृत्वरूपसादृश्याभिधानात् कर्तृभिधानमस्ति द्वितीये साम्प्रतमिति निपातेन योग्यः इत्यर्थकेन कर्माभिधानमस्ति इति उक्त्वा तत्रापि अभिधानं वर्तते इति अतः कर्तृत्वग्रहणं कर्मत्वस्यापि विपलक्षणम् अत्र कर्तृत्वकर्मत्व इत्यादि कर्तृत्वम् अत्र सर्वत्र कर्तृत्वकर्मत्वमिति द्वेधा लिखितम् अस्तु उपलक्षणं तदुपात्ते इति निपातोपात्ते अर्थः तदुपात्तभावनाय अत्र प्रायः मूले इवादिनिपातोपात्तकर्तृत्वसंसर्गेणीति स्यात् कर्मत्वस्यापि विपलक्षणम् अत्र तु अस्माकं तु मूले कर्मत्वमिति लिखितमेव अस्ति द्वितीये तदुपात्ते इति निपातोपात्ते तदुपात्तभावनायां नाम निपातोपात्तभावनायाम् इत्यर्थः निरूपितं चैतत् प्राक् प्रथमाप्रयोजकविचारावसरे एवं पाणिनिमतेन प्रथमार्थनिरूपणं समाप्तम् अग्रे कात्यायनमतानुरोधेन प्रथमार्थनिरूपणम् अस्ति तत् अग्रिमकक्षायां पश्यामः नमस्कारः